ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र रक्ताद्यर्थकप्रकरणे तद्धितेषु रक्ताद्यर्थकप्रकरणे भवामः। अस्य रक्ताद्यर्थकप्रकरणस्य अस्माकं क्रमे तत्र 15 पाठः गतपाठः प्रवृत्तः। तस्मिन् 15 पाठे अस्माभिः तत्र क्रमशः एते विषयाः पठिताः। तत्र सर्वादौ विगतपाठे आरब्धयोः सूत्रयोः तत्र उदाहरणानि अपि च तत्र सैद्धान्तिकाः विचाराः अपि दृष्टाः। तत्सूत्रद्वयमासीत् गोत्रोक्षोष्ट्रोर्भ्रराजराजन्यराजपुत्रवत्समनुष्याजाद्वुञ् इति। ततः च युवोरनाकौ इति। तत्र अस्माभिः तदेव नाम ग्लुचुकायनिकम् एवं खलु ग्लुचुकायनीनां समूहः एवं खलु ग्लुचुकायनीनां समूहः ग्लौचुकायनम् इति रूपं साधितम्। एवमेव गोत्रोक्षोष्ट्रो इत्यत्र सूत्रे विद्यमानानि शब्दरूपाणि आदाय औक्षकं, राजकं, मानुष्यकं, राजन्यकं, राजकम्, आजकं, वात्सकं, मानुष्यकम्, आजकम् इत्यादीनि सर्वाणि अपि उदाहरणानि तत्र साधितानि। तत्र राजन्य अपि च मनुष्य इत्यनयोः शब्दयोः तत्र यकारस्य लोपः न भवतु तदर्थम् अस्माभिः वार्तिकमेकं पठितं। प्रकृत्या अके राजन्यमनुष्ययुवानः। तत्रैव प्रसङ्गवशात् युवच्छब्दविषये अपि तत्र व्यवस्था दृष्टा इति। अपि च तत्र यौवनकं तत्र युवन् शब्दस्यापि तत्र लोपः भवति। तर्हि तत्र कथं युवन् इत्यस्मात् कथं विग्रहः तत्र तदेव यूनां समूहः यौवनकम् इति अपि तत्र विशिष्टः प्रयोगः अस्माभिः तत्र दृष्टः। एवं किल। ततः नाम तत्र वस्तुतः यौवनकमिति यूनां समूहः इति न वक्तुं शक्यते। यतः तस्य समूहः इत्यस्मिन् अर्थे तत्र नाम वुञः प्रत्ययविधानसन्दर्भे युवन् शब्दस्य परिगणनं न कृतं वर्तते। अतः तदेव युवत् तत्र यूनः भावः इत्यस्मिन् अर्थे वा तत्र यौवनकमिति प्रयोगः साधनीयः। तत् मनोज्ञादित्वात् वुञ् तत्र प्रत्ययः उक्तः भवतु। नाम वस्तुतः तद् वार्तिके सः अपि शब्दः पठितः, अतः तत्सम्बद्धं प्रत्ययं तत्र वयं पठितवन्तः। अन्यथा मुख्यतया तु विचारः तत्र अस्माकं तत्र ब्राह्मणशब्दमादाय नैव राजन्यशब्दम् आदाय मनुष्यशब्दमादाय च आसीत्। ययोः च पाठः साक्षात् तत्र सूत्रे एव कृतः आसीत् भवतु। नाम ततः तत्र अस्माभिः अग्रे सूत्रं पठितं केदाराद्यञ्च इति। केदारशब्दात् तस्य समूहः इत्यस्मिन् अर्थे ञञ् इति प्रत्ययः भवति। ततश्च वार्तिकं पठितं गणिकाया ञैति वाच्यम् एवं खलु। गणिकानां समूहः गाणिक्यम् इति तत्र प्रयोगः अस्माभिः साधितः। ततः ठञ् कवचिनश्च इति सूत्रं पठितं। नाम कवचिन् इत्यस्मात् शब्दात् ठञ् इति प्रत्ययः भवति। पुनः केदार इत्यस्मात् शब्दात् ठञ् अपि भवति। अतः ठञ् कवचिनश्च इत्यत्र च ग्रहणेन गतसूत्रात् केदारशब्दस्यापि अनुवर्तनं भवति इति अत्र उच्यते।
अतः तत्र कावचिकम् इति रूपं कैदारिकम् इति च रूपं तत्र साधितं। ततः तत्र ब्राह्मणमाणववाडवाद्यन् इति सूत्रं पठितम्। तत्र ब्राह्मणशब्दात् माणवशब्दात् वाडवशब्दात् च तस्य समूहः इत्यस्मिन् अर्थे यन् इति प्रत्ययः भवति। क्रमशः ब्राह्मण्यं माणव्यं वाडव्यम् इत्यादीनि रूपाणि तत्र भवन्ति इति अस्माभिः तत्र पठितम्। ततः परं तत्र इमानि तत्र शब्दरूपाणि साधितानि। गतपाठे व्याख्यायाः अन्तिमा पङ्क्तिः क्षन्तव्यः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्। तत्र आदौ कारिका पठिता एका। अपत्ये कुत्सिते मूढे मनोरौत्सर्गिकः स्मृतः नकारस्य च मूर्धन्यः तेन सिद्ध्यति माणवः इति। ततः इति मनोर्ज्ञाता वञ्यतौ शुक्च इति सूत्रे भाष्यम् इति एतावान् विषयः गतपाठे अस्माभिः तत्र पठितः। इदानीं तावत् वयम् अग्रिमस्य पाठस्य आरम्भं कुर्मः। एषः पाठः, अग्रिमः पाठः रक्ताद्यर्थकप्रकरणस्य 16 पाठः इदानीम् आरब्धः भवति। अस्मिन् 16 पाठे तत्र सूत्रं तु न, वार्तिकम् अग्रे अस्ति। तद्वार्तिकं पठामः। वार्तिकम् एवं भवति। पृष्ठादुपसङ्ख्यानम् इति तत्रुच्यते। तस्य आदौ पदच्छेदं पश्यामः। पृष्ठात् इति पञ्चमी विभक्तेः एकवचनम्, उपसङ्ख्यानम् इति प्रथमान्तं। नाम कः अर्थः? नाम कस्य उपसङ्ख्यानं कर्तव्यं तत्र व्याख्याता कथयति। यन इति शेषः, अर्थात् यनः नाम यन् इति प्रत्ययस्य शेषः। तत्र यन् इति प्रत्ययस्य विधानं केन? पृष्ठ इति शब्दादपि कर्तव्यं। सम्यक्। ब्राह्मणमाणववाडव इति तु एते शब्दाः तु सूत्रे परिगणिताः, परन्तु अन्योपि शब्दः कश्चन वर्तते, तस्मादपि यन् प्रत्ययः वक्तव्यः, तस्य समूहः इत्यस्मिन् अर्थे। तर्हि तत्रुच्यते, उदाह्रियते किं? पृष्ठ्यः षडः इति मूले पश्यन्तु उदाहरणं। पृष्ठ्यः षडः। तर्हि तत्र विग्रहः कथं? तद्विग्रहं कथयति। अत्र उदाहरणं किं साधनीयमस्ति? पृष्ठ्यः इति उदाहरणं साधनीयमस्ति। तत्र विग्रहं प्रदर्शयति, पश्यन्तु। षण्णाम् अह्नां समाहारः षडः इति। समाहारे द्विगुः इति। राजाहस्केभ्यश्टच् इति टचि टिलोपः इति तु षडः इत्यस्य रूपसिद्धिः कृता। अस्माकं लक्ष्यं प्रकृते षडः इत्यस्य रूपस्य सिद्धिः कर्तव्या इति नास्ति, परन्तु षडः इति तत्र विशेष्यपदम् अस्ति। तस्य विशेषणपदम् अस्ति पृष्ठ्यः। तत् पृष्ठ्यः इति रूपम् अस्माभिः साधनीयं वर्तते। सम्यक्। अतः तत्र षडः इति यत् विशेष्यपदं वर्तते तस्य उदाहरणस्य सम्यक्तया बोधः जायेत। नाम पृष्ठ्यः षडः इति समग्रस्यापि उदाहरणस्य सुष्ठुबोधः जायेत इति एतदर्थं तस्य अर्थः उक्तः। नाम षडः इत्यस्य को अर्थः? यथा सप्तानाम् अह्नां समाहारः सप्ताहः इति खलु भवति, तद्वत् षण्णाम् अह्नां समाहारः षडः भवति इत्यर्थः। सम्यक्। तत्र उक्तमेव यत् राजा तस्य रूपसिद्धिः उक्ता। अग्रे किं कथयति पश्यन्तु। रथन्तर बृहद् वैरूप वैराज शाक्वर रैवताख्यानि षट् पृष्ठाख्यस्तोत्राणि। नाम तत्र सामसु वा अथवा सङ्गीतशास्त्रे वा तत्र षट् स्तोत्राणि सन्ति। तेषां षट् स्तोत्राणां तत्र पृष्ठम् इति नाम भवति।
अथवा तेषां सम्बोधकः शब्दः पृष्ठशब्दः भवति। ते कति षड् सन्ति, ते अत्र परिगणिताः सन्ति एतेन। प्रथमः रथन्तरः, द्वितीयः बृहत्, तृतीयः तत्र वैरूपः, चतुर्थः वैराजः, पञ्चमः शाक्वरः, षष्ठः रैवतः इति। इमानि स्तोत्राणि वर्तन्ते, नाम स्तोत्रविशेषाः एते वर्तन्ते। कथयति तद्युक्तानि अहानि इति। नाम तैः स्तोत्रैः युक्तानि यानि अहानि वर्तन्ते तानि पृष्ठानि भवन्ति, लक्षणया उच्यते। तानि पृष्ठानि भवन्ति, लक्षणया अयं प्रयोगः उच्यते। नाम तानि स्तोत्राणि अपि पृष्ठसंज्ञकानि, तद्युक्तानि अहानि अर्थात् दिनानि अपि पृष्ठानि एव। कुतः? लक्षणया। तेषां समूहः इति विग्रहः, अर्थात् पृष्ठानां समूहः इति विग्रहः कर्तव्यः। कस्य? पृष्ठ्यः इति शब्दस्य। तर्हि पृष्ठं किं भवति इति बोधितम् अस्माकं कृते। इदानीं पृष्ठानां समूहः इत्यस्मिन् अर्थे पृष्ठ इत्यस्मात् शब्दात् पृष्ठादुपसङ्ख्यानम् इत्यनेन वार्तिकेन यन् प्रत्ययः कर्तव्यः इत्यर्थः। अतः पृष्ठ यन् इत्यवस्थायां तत्र आदिवृद्धेस्तु अत्र प्रसङ्गः एव नास्ति, अतः निमित्तं किमपि नास्ति। अतः पृष्ठ इत्यत्र ठकारोत्तरवर्ती अकारः वर्तते, तस्य लुक् भवति, पृष्ठ इति आयाति। पृष्ठ या पृष्ठ्या इति लभ्यते। ततः सुप्रत्ययः आगच्छति, सस्य रुत्वविसर्गे सति पृष्ठ्यः इति रूपं सिद्ध्यति। कः सः पृष्ठ्यः इति चेत् सप्ताहः पृष्ठ्यः इति। एवं खलु इति एतद्वार्तिकगतः कश्चन विशेषः भवति। सम्यक्। अग्रे अधुना तत्र अग्रिमं सूत्रं पठनीयम् अस्ति। सूत्रम् अस्ति ग्रामजनबन्धुभ्यस्तल् इति। सूत्रस्य पदच्छेदः ग्रामजनबन्धुभ्यः इति एकं पदं वर्तते, पञ्चमी विभक्तेः बहुवचनान्तं पदं वर्तते। तल् तल् इति विधीयमानं प्रथमान्तं वर्तते, प्रत्ययः एषः तल् इति। तत्र ग्रामश्च जनश्च बन्धुश्च ग्रामजनबन्धवः तेभ्यः ग्रामजनबन्धुभ्यः एवम् इतरेतरयोगद्वन्द्वः भवति। अस्मिन् पदे इतरेतरयोगद्वन्द्वसमासो वर्तते इत्यर्थः। तस्य समूहः इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च ये तत्सर्वमपि तत्र अनुवर्तते इत्यर्थः। तत्र अग्रे सूत्रार्थः द्रष्टव्यः। मूले सूत्रार्थः नास्ति, व्याख्याता शेषपूर्णेन सूत्रार्थं कथयति। किं? समूह इत्येव, नाम तस्य समूहः इत्यस्मिन् अर्थे एव इत्यर्थः। नाम ग्रामाणां समूहः, जनानां समूहः, बन्धूनां समूहः इत्यस्मिन् अर्थे तल् प्रत्ययो भवति इत्यर्थः। सम्यक्। ग्रामते इत्यादि तत्र मूले उदाहरणानि दत्तानि खलु। किं? ग्रामता, जनता, बन्धुता। तत्र कथयति व्याख्याता ग्रामाणां जनानां बन्धूनां च समूहः इति विग्रहः। एवं खलु। तर्हि ग्रामशब्दात् तल् प्रत्ययः, जनशब्दात् तल् प्रत्ययः, बन्धुशब्दादपि तल् प्रत्ययः, तल् प्रत्ययस्य ता अवशिष्यते। सम्यक्। सर्वत्रापि अदन्तत्वात् टाप् भवति। अतः ग्रामता, जनता, बन्धुता इत्यादीनि इत्यादयः शब्दाः एते प्रयोगाः एते सिद्ध्यन्ति। तर्हि तत्र जिज्ञासा जायते, किं भोः, इतः पूर्वम् अस्माभिः समूहार्थे रूपाणि दृष्टानि। तत्र ब्राह्मण्यं, कैदार्यं, गाणिक्यं, वाडव्यं, माणव्यम् एतादृशानि रूपाणि, काकं, बाकम् इति आरम्भादेव नपुंसकलिङ्गे प्रयोगाः दृष्टाः।
अत्र कथं स्त्रीलिङ्गम् इति चेत् तत्र उच्यते, तत्र कथयति अग्रे, व्याख्याता कथयति, मूले तु नोक्तं, व्याख्याता कथयति। तलन्तानां स्त्रीत्वं लोकात् इति। नाम तलप्रत्ययान्ताः शब्दाः स्त्रीलिङ्गे भवन्ति इति कुतः एषः नियमः? नाम लोके तथा श्रूयते, लिङ्गं लोकात् आश्रीयते। अथवा अन्यमुपायमपि कथयति, तलन्तं स्त्रियाम् इति लिङ्गानुशासनसूत्राच्च, नाम पाणिनीय लिङ्गानुशासनाख्ये ग्रन्थे तत्र तलन्तं स्त्रियाम् इत्युच्यते। तच्च अस्माभिः पूर्वमपि पठितं, तलन्तं स्त्रियां त्वान्तं तु क्लीबे इति पूर्वं पठितं वा पठिष्यते वा, पठितमिति स्मरामि। अस्तु, द्रक्ष्यामः। लिङ्गानुशासनस्य तद् सूत्रद्वयं भवति। सम्यक् भवतु। तर्हि तेन उच्यते, नाम तलन्तः तलन्तं यत् शब्दस्वरूपं भवति तद् स्त्रीलिङ्गे भवति, पुंलिङ्गे तु न भवति इत्यर्थः। इति लिङ्गानुशासने अपि नियमः वर्तते, किञ्च लोकादपि तथा अस्माभिः तलन्तानां स्त्रीलिङ्गं गृहीतुं शक्यते इत्यर्थः। सम्यक्। अग्रे वार्तिकमत्र वर्तते। किं? गजसहायाभ्यां चेति वक्तव्यम् इति। गजसहायाभ्याम् इति पञ्चमी विभक्तेः द्विवचनान्तं भवति पदं। च इति अव्ययं, वा क्षन्तव्य इति अव्ययं, वक्तव्यम् इति प्रथमान्तं नपुंसकलिङ्गे। कोऽर्थः? व्याख्याता कथयति, आभ्यामपि, अर्थात् काभ्यां? गजसहायाभ्यां, नाम गज इति शब्दात् सहाय इति शब्दाच्च समूहे तलिति वक्तव्यम् इत्यर्थः। नाम समूहे तल् इति प्रत्ययः वक्तव्यः इति अर्थः। सम्यक्। तत्र अग्रे उच्यते, रूपसिद्धिः तु कर्तव्या। किमुच्यते? गजानां समूहः इत्यस्मिन् अर्थे तल् प्रत्ययः सति गजता इति रूपं भवति। सहायानां समूहः सहायता इति रूपं सिद्ध्यति। सम्यक्। स्त्रीलिङ्गम् एव भवति अदन्तत्वात्, नाम तलन्तस्य अदन्तत्वं भवति, अदन्तत्वात् स्त्रीत्वे टाप् प्रत्ययो भवति, टापि सति गजता सहायता इत्यादीनि रूपाणि सिद्ध्यन्ति इत्यर्थः। समीचीनं भवतु। अग्रे पुनः एकं वार्तिकं वर्तते। वार्तिकम् इत्थं वर्तते, अह्नः खः क्रतौ इति। तत्र पुरतः संख्या, नाम द्वे संख्ये प्रदत्ते वर्तते, वार्तिकसंख्ये। नाम द्वयोः वार्तिकयोः तत्र एकवार्तिकत्वेन पाठः कृतः स्यात् इति भाति। सम्यक्। अस्तु, भवतु। नाम व्याख्याता कथयति, वार्तिकमिदम्। अस्तु, तर्हि कथम् अत्र पदच्छेदः कथम् इति चेत् अह्नः। अह्नः इत्यत्र पञ्चमी विभक्तेः एकवचनं। कस्य? अहन् इति शब्दस्य। नाम अहन् इति शब्दात् खः इति प्रथमान्तं वर्तते। क्रतौ इति क्रतु इति शब्दस्य पुल्लिङ्गे तत्र पञ्चमी विभक्तेः एकवचने रूपं भवति, क्रतौ इति। अग्रे तत्र कथयति व्याख्याता, वार्तिकस्य अर्थं कथयति। किं कथयति तत् पश्यामः। क्रतौ वर्तमानात् अहन् शब्दात्, नाम क्रत्वर्थे विद्यमानः यः अहन् इति शब्दः, क्रतुः नाम यज्ञविशेषस्यापि नाम भवति। अन्यः अपि अर्थः यदि स्यात् तर्हि तु तदर्थम् अस्माभिः कोशः एव द्रष्टव्यः। अस्तु, क्रतुशब्देन अत्र यज्ञः एव ग्राह्यः। भवतु। नाम तर्हि किमुच्यते?
क्रतौ वर्तमानात् अहन् शब्दात् नाम कृत्वर्थे विद्यमानः यः अहन् शब्दः दिवसार्थे तु प्रयुज्यते एव, परन्तु कृत्वर्थे अपि प्रयुज्यते इति अत्रत्य विवरणेन ज्ञायते। अग्रे कथयति समूहे अर्थे खप् प्रत्ययो वाच्यः इत्यर्थः। अहन् शब्दात् समूहे अर्थे खप् प्रत्ययः वक्तव्यः, परन्तु सः अहन् शब्दः क्रत्वर्थे भवेत् न तु दिवसार्थे इत्यर्थः। अतः तत्र प्रयोगः उच्यते, नाम उदाह्रियते। किम्? अहीन इति। एवं किल, तत्र मूले एव उदाहृतं किल, अहीनः। कथयति अहशब्देन सौत्यान्यहानि विवक्षितानि इति कथयति व्याख्याता। तत्र मूले तु तावत् तत्र कश्चन अर्थः विहितः। मूले किमुच्यमानं वर्तते? अहर्गणसाध्यसुत्याकः क्रतुरित्यर्थः। अस्याः पङ्क्तेः तत्र स्पष्टता अग्रे भविष्यति, करिष्यते। आदौ तत्र किं कथयति मूले पश्यन्तु, व्याख्यातारं पश्यन्तु। अहशब्देन सौत्यानि अहानि विवक्षितानि। नाम सौत्याख्यानि अहानि नाम सौत्यानि इति कानिचन दिनानि भवति, नाम दिनविशेषाणां काचित् संज्ञा अथवा किञ्चन नाम तत्र भवति, तादृशानि दिनानि तत्र विवक्षितानि भवन्ति। अर्थात् तत्र यज्ञक्रियाविशेषाः येषु दिवसेषु भवन्ति तादृशानि दिनानि तत्र सौत्यानि इति कथ्यन्ते। अतः प्रकृते अहशब्देन तादृशानि दिनानि एव प्रकृते विवक्षितानि भवन्ति। तादृशानां दिनानां समूहः तद् कथयति, तेषां समूहः इति विग्रहः। एवं न वस्तुतः अहशब्दः क्रतुवाचकः एव अत्र, परन्तु तेन अहशब्देन नाम कीदृशाः क्रतवः विवक्षिताः नाम तदेव तत्र नाम सौत्याः क्रतवः अथवा सौत्यानि अहानि अत्र विवक्षितानि भवन्ति इति। नाम दिनानि दिवसार्थस्तु अत्र नास्ति एव प्रकृते तु, तद् याज्ञिकक्रियाविशेषाः विवक्षिताः वर्तन्ते, येषां सौत्यम् इति नाम भवति। अतः तानि सौत्यानि प्रकृते विवक्षितानि भवन्ति अहन् शब्देन इति अर्थः। तेषां समूहः नाम तादृशानां तेषाम् अह्नां समूहः, यानि च सौत्यार्थे उपयुज्यन्ते अथवा क्रत्वर्थे उपयुज्यन्ते, नाम यज्ञार्थे उपयुज्यन्ते इत्यर्थः। कथयति अहन् शब्दात् खः, नाम अहन् इत्यस्मात् शब्दात् ख प्रत्ययः भवति, तस्य ईनादेशः केन? आयने ईनि यः फडगजगां प्रत्ययादीनां। सम्यक्। तर्हि स्थितिः लभ्यते, अहन् ईन इति स्थितिः प्राप्ता भवति। ततः अग्रे तत्र उच्यते अह्नष्टखोरेव इति टिलोप इति भावः इत्यनेन टिलोपः भवति। का स्थितिः? किमवशिष्यते? अहन् इत्यत्र अन् इति खलु टिभागः, तस्य लोपः भवति, अह् इति अवशिष्यते। अह् ईन मेलनेन अहीन इति रूपं सिद्धं भवति। सुप्रत्ययः सस्य ऋत्वविसर्गे सति अहीनः इति सिद्ध्यति। एवं खलु। अग्रे कथयति फलितमाह अहर्गणेति आह्न इति। तत्र मूले पश्यन्तु, अहर्गणसाध्यसुत्याकः क्रतुः इत्यर्थः। अहर्गणेन साध्यः यः क्रतुः नाम यज्ञः वर्तते, सुत्याकाख्यः यः यज्ञः वर्तते, सः अत्र अहीनशब्देन उच्यते। अतः एषः विशेषः एतत् सूत्रे वर्तते, अर्थे च विशेषः भवति। नाम तद् सूत्यशब्दप्रयोगः यः वर्तते सः यज्ञादिप्रसङ्गे याज्ञिकः सः प्रयोगः अथवा वैदिकः सः प्रयोगः। उदाहरणं तु लोकेपि व्यवह्रियते।
अहीनः इति उदाहरणम् इति तत्र मूले उक्तं। नाम अहर्गणसाध्यसुत्याकः इत्यर्थः। नाम काश्चन क्रियाः वर्तन्ते अथवा केचन यज्ञक्रियाविशेषाः सन्ति, तेषां समूहः। यश्च समूहः अनेकस्य दिनस्य तत्र समूहेन साध्यः भवति अथवा निर्मातुं शक्यते अथवा वक्तुं वा शक्यते इति उक्त्वा अग्रे उच्यते किम् आह्न इति प्रत्युदाह्रियते। नाम प्रत्युदाहरणम् उपस्थापयति। किम् आह्न इति तत्र किं कथयति? क्रतौ किम् आह्नः। नाम कृत्वर्थः यत्र नास्ति तत्र तु खप् प्रत्ययः न भवति, तत्र तु अणेव भविष्यति इति तत्र कथयति। अह्नां समूहः इति विग्रहः। अहीनः इत्यत्र एवं रीत्या विग्रहः न क्रियते, एवं खलु? न विग्रहस्तु तत्रापि एवमेव अस्ति, परन्तु कृत्वर्थः नास्ति तत्र। क्व अह्नां समूहः इत्यत्र तु तत्र सामान्यः सरलः समूहः विवक्षितः वर्तते। नाम तेन कृत्वर्थः अपि गम्यमानः स्यात् इति विवक्षा नास्ति, सामान्यः एव समूहार्थः विवक्षितः वर्तते। अतः एव तत्र अग्रे उच्यते इह कृत्वप्रतीतेः नख इति भावः। नाम क्रतुः इत्यस्य अप्रतीतेः नाम प्रतीतेः अभावकारणात् न खः नाम खप्रत्ययः अत्र न भवति इति भावः। नाम इति अर्थः अत्र ग्राह्यः इति। ततः अग्रे कथयति अचित्तः स्थितेनोष्ठक् इति अग्रे सूत्रम् आगमिष्यति। इति ठकमाशङ्क्याः नाम तेन ठक् स्यात्। तर्हि तत्र उच्यते इहेति मूले पश्यन्तु। इह खण्डिकादित्वादञ् इति नाम खण्डिकादिभ्यश्च इति सूत्रम् अग्रे पठिष्यते। तत्सूत्रे गणपाठसामर्थ्यात् प्रकृते तत्र अञ इति किमुक्तम् इत्यञित्यर्थः। नाम इति ऐ इति प्रत्ययः भवति इत्यर्थः। क्व आह्नः तर्हि आह्न इत्यत्र अण् नास्ति, ऐ इति अस्ति इत्यर्थः। परन्तु तदेव कृत्वर्थः नासीत् इति कृत्वा कृत्वर्थाभावे तत्र तेन तस्य समूहः इत्यस्मिन् अर्थे खप्रत्ययः न लब्धः। अतः आह्नः इत्येव प्रयोगः कृत्वाभावार्थे भवति इत्यर्थः। इत्यस्ति। तर्हि आह्न इत्यत्र तदेव खण्डिकादित्वात् ऐ प्रत्ययः भवति। अत एव च तत्र अनष्टखोरेव इति नियमात् टिलोपः अपि न भवति इत्युच्यते। तदेव अग्रे कथयति खण्डिकादिभ्यश्च इति ऐ इत्यर्थः। नन्वेवं सति अन् इति प्रकृतिभावस्य अणिविहितस्य अत्र असम्भवात् टिलोपः स्यात् इति। एवं किल? नाम अन् इत्यनेन तु तत्र अणपरतः यदा भवति तदा एव खलु तत्र प्रकृतिभावः उच्यते। अतः प्रकृते तु सः प्रकृतिभावः तर्हि न स्यात्, एवं खलु? क्व यत् प्रत्युदाहरणम् अधुना आरब्धं वर्तते किं तत्र क्रतौ किम् आह्नः इत्यादाय यत् प्रत्युदाहरणम् आरब्धं वर्तते तत्र इदं चिन्तनं प्रवर्तते सर्वमपि। अतः प्रकृतिभावः यदि न स्यात् तर्हि अन् इत्यस्य लोपः स्यात्। तर्हि आह्नः इति कथम्? अहन् इत्यत्र अन् इति लुप्तः यदि तर्हि आह् इति अवशिष्टं भविष्यति। ऐ सति आह् आह सस्य रुत्वविसर्गः सति आहः इति रूपं भविष्यति।
एवं खलु। परन्तु तथा न तत्र उच्यते। नाम तदेव अन् इति प्रकृतिभावस्य अणि विहितस्य अत्र असम्भवात् टिलोपः स्यात् इत्यतः अह्नष्टखोरेव। नाम अहन् शब्दस्य टिलोपः यदि वक्तव्यः तर्हि कदा टखोरेव, नाम टप्रत्ययः खप्रत्ययः च यदा परतः भवति तदैव इति। प्रकृते तु परतः तत्र टप्रत्ययः नास्ति, खप्रत्ययः नास्ति, यथा अहीन् इत्यत्र आसीत्। प्रकृते तु तत्र ऐ प्रत्ययः वर्तते, उक्तं खलु खण्डिकादित्वात् खण्डिकादित्वाद् अञ् इति यत् सूत्रम् अग्रे पठिष्यते अस्माभिः, खण्डिकादिभ्यश्च इति। अत्र तु ऐ अस्ति। ऐ परतस्तु टिलोपः तत्र न भविष्यति। कुतः? अह्नष्टखोरेव इति नियमात् अति। एवं खलु। अतः अग्रे कथयति टिलोपाभावे सति अल्लोपो नः, नाम टिलोपः यदा न भवति तदा अल्लोपो नः इत्यस्य प्रवृत्तिः भवति। नाम अन् इत्यत्र यः अकारः अस्ति तस्य लोपः भवति। कथ्यते इति अकारलोपे आह्नः इति रूपं। तर्हि आदिवृद्ध्यादिकं कृत्वा आहन् इति आसीत् खलु। हकारात् परतः यः वर्तते अकारः तस्य लोपः भवति। अतः आह्न इति लभ्यते। अयः अ आगत्य तेन सह युक्तः भवति। अतः आह्म इति शब्दात् सुप्रत्यये सति आह्मः इति रूपं सिद्धं भवति इत्यर्थः। सम्यक्। इति कश्चन विशेषः अत्र उक्तः। कस्मिन् विषये? तदेव एतद् वार्तिकं किम् आरब्धमासीत् अस्माभिः? अह्नः कः कृतौ इति वार्तिके। प्रत्युदाहरणेपि अत्र विशेषः वर्तते, अहीनः इति उदाहरणे तु वर्तते एव। अतः तत्र एषा व्यवस्था ज्ञातव्या। भवतु नाम तत्र मूले नाम तत्र उक्तं खलु अहीन इत्येतदनन्तरम् अहरगणसाध्यसुत्याकः क्रतुः इति। तत्र सुत्याकशब्देन नाम इदमेव ग्राह्यं। नाम अहरगणः साध्यते येन क्रतुना, परन्तु तस्य सुत्याकः इत्यपि विशेषणं दत्तं। नाम तदेव प्रकृते एतत्तु उक्तमेव। नाम काश्चन क्रियाः वर्तन्ते, नाम केचन क्रियाविशेषाः वर्तन्ते, तेषां यः समूहः नाम तादृशक्रियाणां यः समूहः यः बहुभिः दिनैः यः समूहः निर्मितः, नाम बहूनां दिनानां यः समूहः निर्मितः भवति तेन यत् साध्यं भवति तत् किं? सुत्याक् इति नाम तस्य वर्तते। सुत्याकनाम्ना तद् व्यवह्रियते इत्यर्थः। इदानीं सुत्याक् इत्यस्य शाब्दिकः अर्थः अथवा तदेव व्युत्पत्तिगतः अर्थः यः अस्ति सः तु चिन्तनीयः। एवं खलु। नाम तदेव तत्र अहन् शब्दः क्रत्वर्थे प्रयुक्तः सत्यं, स च क्रतुः कीदृशः चेत् अहर्गणसाध्यसुत्याकः क्रतुः सः वर्तते। अहर्गणविषयस्तु तत्र ज्योतिषे प्रसिद्धः भवति। सूर्यसिद्धान्तादिग्रन्थेषु अहर्गणविषयः प्रसिद्धः भवति। तत्र सुत्याकशब्दः कस्मिन् अर्थे प्रयुज्यते इति अत्र याज्ञिकविधानप्रसङ्गाः द्रष्टव्याः अथवा ज्योतिषे कदाचित् तद्विषये कश्चन विशेषः स्याद्वा इति तत्र उह्यते। एवं किल। भवतु वयम् अग्रे इदानीं प्रविशामः। कदाचित् सुत्याकशब्दः अग्रिमेषु प्रकरणेषु आगच्छेत क्वचित्, तर्हि अस्य अर्थविषये वयं विचारं करिष्यामः। सद्यः तु अत्र अह्नां समूहः अहीनः क्रत्वर्थे भवति, एतावत्तु वयं बुद्धौ स्थापयामः। ततः भिन्नार्थे आह्नः इति प्रयोगः भवति इति तु अस्माभिः बुद्धौ निवेशनीयमेव।
बहु तु नाम अग्रे इदानीम् अत्र वार्तिकं वर्तते। वार्तिकम् एवं वर्तते, कथमिति चेत् पर्ष्वाणस् वक्तव्यः इति। इदञ्च वार्तिकम् अस्माभिः इदं प्रथमतया न श्रूयमाणं वर्तते, पठ्यमानं तु इदं प्रथमतयैव। परन्तु अस्य वार्तिकस्य श्रवणम् अस्माभिः इको सवर्णे शाकल्यस्य ह्रस्वश्च इति सूत्रपठनवेलायां तत्र सन्धिप्रकरणे कृतम् आसीत्। भवन्तः कदाचित् स्मरेयुः इति अहं भावयामि। तत्र एकं वार्तिकं पठ्यते स्म, किं सिति च। यद्यपि मूले तत्र इदं वार्तिकं न पठ्यते, मूले तु अत्रैव पठ्यते, परन्तु सिति च इति वार्तिकस्य उदाहरणं तत्र पार्श्वम् इति यत् स्वीक्रियते, तस्य उदाहरणस्य साधनाय तत्र पर्ष्वाणस् वक्तव्यः इति वार्तिकमपि वयं स्मरामः व्याख्यायां। भवतु नाम किं कथयति अग्रे नाम आदौ पदच्छेदं पश्यामः अस्य वार्तिकस्य। कथं पर्ष्वा इति तत्र एकं पदं वर्तते। पर्ष्वा धेन्वा इतिवत् रूपं भवति, परशुशब्दः स्त्रीलिङ्गे भवति, अतः धेन्वा इतिवत् पर्ष्वा इति रूपं भवति। णस् इति विधीयमानं प्रथमान्तं भवति। वक्तव्यः इति प्रथमान्तं। कः वक्तव्यः? णस् वक्तव्यः इति। पर्ष्वाः इति पञ्चमीविभक्तेः एकवचनं, यथा धेन्वाः इति भवति तथा। अतः कथयति व्याख्यातारं पश्यन्तु। पर्शुशब्दः उकारान्तस्त्रीलिङ्गः, पार्श्वगतम् अस्थिवाचि। नाम पार्श्वगत अस्माकं नाम शरीरस्य पार्श्वभागे तत्र स्कन्धस्य अधः उदरस्य किञ्चित् उपरि तत्र विद्यमानम् अस्थि यद् भवति तस्य कृते उच्यते पर्शुः इति। स च शब्दः स्त्रीलिङ्गे धेनुवत् रूपाणि भवन्ति। तत्र कथयति तस्मात् रणसि ओर्गुणे प्राप्ते इति। नाम तद् पर्शूनां समूहः इत्यस्मिन् अर्थे पर्शुशब्दात् णस् प्रत्ययः क्रियते। णसः किम् अवशिष्यते? अस् इति अवशिष्यते। नैव अस्न अ इत्येव अवशिष्यते। णकारस्यापि इतिसंज्ञा सकारस्यापि इतिसंज्ञा भवति, उभयोः लोपः भवति, अ इति अवशेषो भवति। अतः तत्र पर्शु अ तत्र तस्मात् णसि ओर्गुणे प्राप्ते, नाम पर्शु अ इत्यवस्थायां तत्र ओर्गुणः इत्यनेन गुणः प्राप्तः भवति, परन्तु सः गुणः नापेक्षितः। तत्र उच्यते सिति च। नाम अत्रैव सूत्रमग्रे आरभ्यते। किं सूत्रं? सिति च। तत्र पदसंज्ञाविधायकानि यानि सूत्राणि प्रथमाध्यायस्य 4थे पादे पठ्यन्ते किल। सुप्त्यन्तं पदं नः के सिति च स्वादिष्व सर्वनामस्थाने, तत्रत्यमिदं सूत्रं वर्तते यद् अधुना अस्माभिः पठ्यमानं वर्तते। तत्र किमुच्यते? सितिपरे पूर्वं पदसंज्ञं स्यात्। नाम सित् प्रत्ययः यदा परतः भवति ततः पूर्वं यद्भवति तस्य का संज्ञा भवति? पदसंज्ञा भवति इति। कथं तत्र अयम् अर्थः क्रियते? सिति इत्यस्य पदस्य प्रथमस्य पदस्य अर्थः कः? स इति यस्य सः सित्, तस्मिन् सिति इति च इति अव्ययपदं भवति। एवं खलु? कथम् अस्य सूत्रार्थः लब्धः तत् कथयति तत्र व्याख्याता किं कथयति तत् पश्यन्तु। सुप्त्यन्तं पदम् इत्यतः पदम् इत्यनुवर्तते, तदा सितिपरे पूर्वं पदसंज्ञम् इति मूले सूत्रार्थं। सितिपरे नाम सित् प्रत्ययः यदा परतः भवति ततः पूर्वं यच्छब्दस्वरूपं भवति तस्य पदसंज्ञा भवति इत्यर्थः। तर्हि इदमपि विशिष्टं सूत्रं पदसंज्ञाविधायकम् अस्माभिः अत्र पठितम्। तर्हि
तदेव अग्रे सित् इत्यस्य विग्रहम् अपि प्रस्तौति व्याख्याता। सकारः इद् यस्य सः सित्। स्वादिषु सर्वनामस्थाने इत्येव सिद्धे भसौन्यापवादोऽयं। अयं यः णस् प्रत्ययः वर्तते सः स्वादिरेव खलु, स्वादिषु अन्तर्भवति खलु सः। स्वादिषु अन्तर्भवति यदि तर्हि स्वादिषु सर्वनामस्थाने इत्यनेन सूत्रेण एव तत्र पर्षु इत्यस्य पदसंज्ञा वक्तुं शक्यते खलु, केन? स्वादिषु सर्वनामस्थाने इत्यनेन एव पदसंज्ञा खलु वक्तुं शक्यते। तर्हि किमर्थम् एतेन सूत्रेण पृथक्तया पदसंज्ञा उच्यते, केन? सिति च इत्यनेन। यतः यः णस् परतः वर्तते सः णस् स्वादिरेव खलु। अतः प्रकृते तद्धितेषु चामादेः इत्यनेन एव पदसंज्ञा सिद्ध्यति। अतः अस्य सूत्रस्य अपेक्षा का इति चेत् सत्यं भवता सम्यक् शङ्कितं, परन्तु तत्र उच्यते, पश्यन्तु, स्वादिषु सर्वनामस्थाने इत्येव सिद्धे भसंज्ञापवादोऽयं, नाम भवसंज्ञायाः अपवादः भवति एषः। कः? सिति च इति सूत्रम्। एवं किल? तर्हि अग्रे तत्र उच्यते अभत्वादिति, नाम तदेव स्वादिषु सर्वनामस्थाने इत्यनेनैव पदसंज्ञायां सिद्धायां पुनः एतत् सूत्रं भसंज्ञायाः बाधनार्थं भवति। नाम एतेन विहितां पदसंज्ञां यचिभमिति सूत्रं बाधितुं न शक्नोति। सुप्तिङन्तं पदम् इति वा अथवा तत्र स्वादिषु सर्वनामस्थाने इति वा क्यचि च इति वा अन्याः पदसंज्ञाः यचिभम् इत्यनेन बाध्येरन्नाम, परन्तु प्रकृते तत्र सिति च इत्यनेन विहिता या पदसंज्ञा अस्ति तस्याः पदसंज्ञायाः स्वादिषु क्षन्तव्य यचिभम् इति भसंज्ञाबाधं कर्तुं न शक्नोति। कुतः? यतः तत्र णसि परतः अथवा सित्सु परेषु स्वादिषु सर्वनामस्थाने इत्यनेनैव तत्र पदसंज्ञायां सिद्धायां पुनः इदं सूत्रं व्यर्थं सत् इदं ज्ञापयति यत् एतत् सूत्रं भसंज्ञायाः अपि अपवादार्थं वर्तते। नाम भसंज्ञायाः अपि बाधः एतेन सूत्रेण भवति इत्यर्थः। अतः तत्र उच्यते किम्? अभत्वादिति। सम्यक् तत्र मूले कथयन्नस्ति, तत्र पश्यन्तु। अभत्वात् ओर्गुणो न इति। ओर्गुणः इत्यनेन प्रकृते गुणः कर्तुं न शक्यते। यतः ओर्गुणः इत्यस्मै सूत्राय भसंज्ञकः वर्णः कश्चन अपेक्षितः भवति। अतः तत्र उच्यते पदत्वेन अनेन भत्वस्य बाधादिति भावः इति। पदत्वेन भत्वस्य बाधः क्रियते। तर्हि भत्वस्य बाधः यदि कृतः तर्हि भत्वम् अपि तत्र न तिष्ठति। नाम तस्य पदत्वमेव वर्तते। कस्य? पशु इत्यस्य, पर्षु इत्यस्य। पर्षु णस्, पर्षु अस् इति अवस्थायां पर्षु इत्यस्य पदत्वमेव अस्ति। पर्षु इत्यत्र विद्यमानः उकारः पदस्य अन्ते एव वर्तते। सम्यक्। अतः एव तत्र भसंज्ञायाः अभावे ओर्गुणः इत्यस्यापि प्रवृत्तिः न भवति इत्यर्थः इति अस्ति अभिप्रायः। यतः ओर्गुणः इत्यस्मै सूत्राय यस्य गुणः कर्तव्यः तस्य भसंज्ञा अपि खलु अपेक्षिता। प्रकृते तु सिति च इत्यनेन पदसंज्ञा विधीयते। पदसंज्ञाकारणात् भसंज्ञायाः बाधः भवति। भसंज्ञा एव यदि नास्ति तर्हि तत्र भसंज्ञायाः अभावे एवं खलु ओर्गुणः इत्यनेन गुणोऽपि न भवति इति अर्थः। अग्रे कथयति। अतः तत्र अग्रे इदानीं कथयति किं? पर्षूणां समूहः पार्श्वम् इति। पर्षु अर्थात्
अणस्प्रत्ययः उक्तः तस्य अवशिष्यते, सः अणित् अस्ति, अतः आदिवृद्धिः भवति। पार्षु अ इति लभ्यते। कथयति इति स्थिते इको सवर्णे शाकल्यस्य ह्रस्वश्च इति शाकल्यह्रस्वप्रकृतिभावयोः शाकल्यह्रस्वप्रकृतिभावयोः नाम शाकल्यमते यः ह्रस्वः भवति अपि च प्रकृतिभावः यः भवति, अर्थात् शाकल्यस्य ह्रस्वप्रकृतिभावौ शाकल्यह्रस्वप्रकृतिभावौ तयोः शाकल्यस्य ह्रस्वप्रकृतिभावयोः इत्यर्थः। इदञ्च सर्वम् अस्माभिः इको सवर्णे शाकल्यस्य ह्रस्वश्च इति सूत्रपठनवेलायां पठितं वर्तते। सम्यक्। तर्हि तत्र उच्यते पर्षु अ इति स्थिते तत्र इको सवर्णे शाकल्यस्य ह्रस्वश्च इति शाकल्यह्रस्वप्रकृतिभावयोः सिति च इति तत्रत्यवचनान्तरेण तन्निषेधः। नाम तेन ह्रस्वसमुच्चितः प्रकृतिभावः प्राप्तः केन? इको सवर्णे शाकल्यस्य ह्रस्वश्च इत्यनेन। परन्तु तत्र एकं वार्तिकं पठितं, किं? सिति च, नाम सिति परतः ह्रस्वसमुच्चितः शाकल्यमते यः प्रकृतिभावः सः न भवति इति तत्रैव एकं वार्तिकं पठितम्। अतः सः विषयः तत्रैव स्पष्टीकृतः अस्माभिः। तेन किं? तेन प्रकृतिभावः ह्रस्वो न भवति। पर्षु इत्यत्र यद्यपि ह्रस्वः आदौ एव अस्ति सः, परन्तु ह्रस्वस्य ह्रस्वविधानं कदाचित् प्रकृतिभावस्य द्योतकं भवति, अपि च सन्धिकार्यं कर्तुं तत्र अवसरं न कल्पयति। यथा चक्रि अत्र इत्यादीनि रूपाणि तत्र साध्यन्ते। अतः प्रकृते अपि तत्र नाम तत्रत्य सिति च इति वचनेन, सिति च इति वार्तिकं भिन्नं, सिति च इति सूत्रं भिन्नं। तेन किं भवति? सिति परतः तत्र ह्रस्वसमुच्चितस्य प्रकृतिभावस्य निषेधः उच्यते। तेन यणादेशः भवति, अर्थात् सन्धिकार्यं भवितुम् अर्हति। अतः तत्र पार्श्वम् इति रूपं सिद्धं भवति। नाम यण् भवति। पर्षु इत्यत्र उकारस्य वकारादेशः भवति। आदिवृद्धिः तु जाता एव अस्ति। पार्श्व सु अम्पुरुरूपादिकं विधाय पार्श्वम् इति रूपं तत्र लभ्यते इत्यर्थः। समीचीनम् इति कश्चन विशेषः अत्र अस्ति। आम्, ततः एतत् सूत्रगतः एषः विचारः अत्रैव समाप्तः। नाम अणस्प्रत्ययार्थं तु वार्तिकं गृहीतं, किं? पर्श्वाणस्वक्तव्यः। परन्तु तत्र पदत्वव्यवस्था सूत्रेण उक्ता, किं? सिति च इत्यनेन इति विशेषः अस्ति अत्र। सम्यक्। तदेव मूले अपि उक्तवान्, पश्यन्तु। अभत्वात् ओरुगुणो न भवति। तदनन्तरं किम् उक्तवान्? पर्षूणां समूहः पार्श्वम् इति रूपं साधितवान्। तच्च अस्माभिः साधितमेव। सम्यक्। इदानीं तत्र अग्रिमं सूत्रम् अस्माभिः पठ्यते। अग्रिमं सूत्रम् इत्थं वर्तते। अनुदात्तादेरञ् इति सूत्रस्य पदच्छेदः। अनुदात्तादेः इति पञ्चमीविभक्तेः एकवचनं भवति। ऐ इति प्रथमाविभक्तेः एकवचनं भवति। अनुदात्तः आदौ यस्य सः अनुदात्तादिः तस्य तस्मात् अनुदात्तादेः। सम्यक्। एवं रीत्या अत्र बहुव्रीहि समासः ज्ञातव्यः। ऐ इत्यत्र तु प्रथमाविभक्तेः एकवचनम् अस्ति। तस्य समूहः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च ये तत्सर्वमपि अत्र लभ्यते अनुवृत्त्या। ततः सूत्रार्थः
मूले तु नोक्तः व्याख्यात्रा शेषपूर्णेन उच्यमानः वर्तते। किं कथयति? समूह इत्येव, नाम तस्य समूहः इत्यस्मिन् अर्थे एव अनुदात्तादिः यः शब्दः, तस्मात् ऐ इति प्रत्ययः भवति। सम्यक् उदाह्रियते। किं? कापोतं मायूरम् इति। तत्र किमपि नास्ति। कपोतशब्दात् कपोतानां समूहः इत्यस्मिन् अर्थे तत्र प्रत्ययः भवति ऐ। केन? अनुदात्तादेरैं। कुतः? यतः कपोतशब्दः अनुदात्तादिः वर्तते। अतः कपोत ऐ आदिवृद्धिः। कापोत अ भत्वात् अकारलोपः। कापोत् अ कापोत सु अं पूर्वरूपादिकं कृत्वा कापोतम् इति रूपं सिद्ध्यति। एवमेव मायूरं, तत्र मयूरशब्दात् ऐ आदिवृद्धिः। मायूर अ भत्वात् अलोपः। मायूर अ मायूर सु अं मायूरम् इति रूपं सिद्ध्यति। तर्हि तत्र उच्यते कथम् अनयोः आद्युदात्तत्वम् इति विषये व्याख्याता तत्र कथयन् अस्ति। किं पश्यन्तु किं कथयति? लघावन्ते द्वयोश्च बफषो गुरुः इति कपोतमयूरशब्दौ मध्योदात्तौ इति भावः। सम्यक्। नाम एतत् फिट् सूत्रम् अस्ति। किं? तत्र शब्दे लघावन्ते द्वयोश्च बह्वशो गुरुः इति एतत् फिट् सूत्रम् अस्माभिः स्त्रीप्रत्ययप्रकरणे पठितम् आसीत्। 24 फिट् सूत्रम् एतत् भवति। एतत् सूत्रं पठितमस्ति पूर्वम् अस्माभिः स्त्रीप्रत्ययप्रकरणे क्वचित् विस्तरेण। तेन सूत्रेण किं क्रियते? तेन सूत्रेण मध्योदात्तत्वं क्रियते। नाम तत्र मध्ये यः स्वरः तस्य उदात्तत्वं क्रियते। तर्हि कपोत इत्यत्र अपि च मयूर इत्यत्र मध्यस्थः यः अस्ति स्वरः तस्य उदात्तत्वं क्रियते। तर्हि अयं शब्दः यः वर्तते कपोतशब्दः मयूरशब्दो वा, सः मध्योदात्तः सम्पद्यते। मध्योदात्तः मध्ये यदा तस्य उदात्तत्वं सम्पन्नं तर्हि तस्मात् अन्ये ये स्वराः अवशिष्टाः सन्ति ते अनुदात्तं पदमेकवर्जम् इत्यनेन अनुदात्ताः सम्पद्यन्ते। अतः इदानीं तत्र कपोतशब्दे मयूरशब्दे च आद्यः यः स्वरः अस्ति ककारोत्तरवर्ती अकारः मकारोत्तरवर्ती अकारः च तस्य इदानीम् अनुदात्तादित्वं नाम अनुदात्तत्वं सम्पद्यते। अतः इदानीम् एषः शब्दः कपोतशब्दः मयूरशब्दश्च अनुदात्तादिः सम्पन्नः। अनुदात्तादिः सम्पन्नः इति कृत्वा इदानीम् अनुदात्तादेरै इत्यस्मात् सूत्रात् ऐ इति प्रत्ययः भवति इत्यर्थः। अतः कापोतं मायूरम् इत्यादीनि उदाहरणानि तत्र सिद्ध्यन्ति इत्यर्थः। कपोतानां समूहः कापोतं, मयूराणां समूहः मायूरम्। तित्तिराणां समूहः तैत्तिरम्। एवं रीत्या तत्र प्रयोगाः। नाम एतत् तैत्तिरम् इति तु वृत्तिकारेण उदाहृतं वर्तते, परन्तु तदेव आद्युदात्तः यः कोऽपि शब्दः लब्धश्चेत् तत्र आद्युदात्तः अनुदात्तादिः यदि यः कोऽपि शब्दः लब्धः तर्हि तस्मात् ऐ प्रत्ययः एतेन सूत्रेण विधीयते। अतः उदाहरणद्वयमपि अस्माभिः अत्र तत्सम्बद्धं पठितम् इत्यर्थः। समीचीनम्। अग्रे तत्र सूत्रं वर्तते। तत् सूत्रं पठनीयं। कथं किं वर्तते? खण्डिकादिभ्यश्च इति। खण्डिकादिभ्यश्च सूत्रार्थं पश्यन्तु। आदौ पदच्छेदं पश्यन्तु। खण्डिकादिभ्यः तदनन्तरं च इति द्वे पदे भवतः।
खण्डिका आदौ येषां ते खण्डिकादयः भवन्ति। च च इति अव्ययपदं भवति। सम्यक्। अस्तु, सूत्रार्थकरणादपि पूर्वं खण्डिकादिगणे के शब्दाः पठ्यन्ते इति अस्माभिः एकवारं तत्र दृष्टिः कर्तव्या। अतः तत्र उच्यते खण्डिका वडवा क्षुद्रकमालवात् सेनासंज्ञायाम् इति तु एकं तत्र गणसूत्रं वर्तते। किं क्षुद्रकमालवात् सेनासंज्ञायां। तदनन्तरम् अग्रे शब्दाः सन्ति भिक्षुक शुक उलूक श्वन् अहन् युगवर्त्रा हलबन्धा एतादृशाः एते शब्दाः खण्डिकादिगणे पठिताः वर्तन्ते। सम्यक्। आम्, तर्हि तत्र उदाहरणे इदानीं प्रवृत्तिः कर्तव्या वर्तते। ततः पूर्वं सूत्रार्थः। व्याख्याता कथयति शेषपूरणेन सूत्रं व्याचष्टे ऐं स्यादिति। मूले पश्यन्तु, खण्डिकादिभ्यः ऐं स्यात्। कस्मिन् अर्थे? तत्र व्याख्याता कथयति समूहे इति शेषः, नाम तस्य समूहः इत्यस्मिन् अर्थे गम्यमाने खण्डिकादिभ्यः खण्डिकादिगणे पठिताः ये शब्दाः वर्तन्ते तेभ्यः शब्देभ्यः ऐ इति प्रत्ययः भवति इत्यर्थः। सम्यक्। तत्र आम्, व्याख्याता कथयति आद्युदात्तार्थमिदं। नाम किं भोः, एतत् सूत्रं कुतः, किमर्थमिदं सूत्रम् इति चेत् आद्युदात्तार्थं गतसूत्रेण यः ऐ प्रत्ययः विहितः सः ऐ प्रत्ययः अनुदात्तादेः विधीयते। अनुदात्तादिः आद्युदात्तः च अनयोः कश्चन भेदः वर्तते खलु। अतः तत्र उक्तं खलु आद्युदात्तार्थम् इदं, नाम आद्युदात्ताः सन्ति ये शब्दाः खण्डिकादयः तेभ्योऽपि ऐ प्रत्ययः भवतु, तदर्थम् इदं सूत्रम् अत्र पठ्यते। एवं खलु। तर्हि अग्रे किं कथयति व्याख्याता तत् पश्यामः। अग्रे तु अग्रिमं सूत्रं प्रति प्रविष्टवान्। वयम् उदाहरणं साधयामः। यद् उदाहरणमत्र प्रदत्तं वर्तते, किम् उदाहरणमस्ति चेत् तत्र उच्यते ऐ स्यात्। उदाहरणं खण्डिकानां समूहः खाण्डिकम् इति। तत्र कृष्णयजुर्वेदस्य खण्डिकनामचरणस्य ये अध्येतारः भवन्ति तेषाम् अध्येतॄणां समूहः किमुच्यते खाण्डिकम् इति। तर्हि तत्र विग्रहः कथं, खण्डिकानां समूहः इति विग्रहः। तर्हि खण्डिकशब्दात् तत्र तदेव एतेन सूत्रेण, केन सूत्रेण, खण्डिकादिभ्यश्च इत्यनेन सूत्रेण अयप्रत्ययस्य विधानम् अवगन्तव्यम्। एतेन अया तस्य समूहः इत्यस्मिन् अर्थे खलु विहितः अयम् ऐ। खण्डिका ऐ आदिवृत्ति, खाण्डिका अ यस्य च इत्यनेन भत्वात् अकारलोपे तद् आ इत्यस्य लोपः क्रियते। खाण्डिक अ, खाण्डिक सुप्रत्ययः तस्य स्थाने अं पूर्वरूपादिकं विधाय खाण्डिकम् इति रूपं तत्र सिद्धं भवति इत्यर्थः। समीचीनम्। एवमेव तत्र विद्यमानानि अन्यानि अपि शब्दस्वरूपाणि दृष्ट्वा सर्वेभ्यः शब्देभ्यः अस्माभिः अयप्रत्ययं विधाय तत्र विशिष्टाः प्रयोगाः वक्तुं शक्यन्ते। यथा तदेव तत्र अपरः शब्दः वर्तते वडवा। तर्हि वडवानां समूहः वाडवम्। भिक्षुक इति शब्दः वर्तते, भिक्षुकाणां समूहः
तत्र भैक्षुकं यतः ऐ प्रत्ययः खलु एतेन क्रियमाणः वर्तते केन खण्डिकादिभ्यश्च इत्यनेन एवमेव तत्र शुकानां समूहः शौकम् उलूकानां समूहः औलूकम् एवं खलु शूनां समूहः अत्र श्वन् शब्दोऽपि वर्तते अतः ऐ प्रत्ययेन तत्र भूयेत किल तर्हि श्वन् ऐ आदिवृद्धिः श्वान श्वान श्वानम् इति खलु स्यात् अथवा सम्प्रसारणादिकमपि अत्र चिन्तनीयं स्यात् ततः तदेव अन्येपि शब्दाः ये सन्ति अत्र तेभ्यः सर्वेभ्यः अपि अस्माभिः यथा यथं प्रत्ययाः कर्तुं न ऐ प्रत्ययः कर्तुं शक्यते अपि च यथा यथं तत्र व्यवस्थायाः नाम रूपसिद्धिगता या व्यवस्था वर्तते तस्याः व्यवस्थायाः प्रवृत्तिः कर्तुं शक्यते सम्यक् अद्यतनपाठे तावत् मित्राणि वयम् एतावदेव पठिष्यामः अग्रिमं सूत्रं चरणेभ्यो धर्मवत् इति सूत्रम् आदाय वयम् अग्रिमे पाठे उपस्थिताः भवामः अद्यतनपाठस्य उपसंहरणम् अत्रैव क्रियते अत्रैव मङ्गलं कुर्मः मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते सर्वेभ्यः श्रोतृभ्यः नमः एवञ्च तत्र रक्ताद्यर्थकप्रकरणस्य अस्माकं क्रमे 16 एषः पाठः सम्पन्नतां गतः नमः सर्वेभ्यः श्रोतृभ्यः।